ओम देवसेनाय नमः ओम सुधाय नमः ओम स्वाहाय नमः ओम लोकमातृभ्यो नमः ओम दत्ते नमः ओम पुष्टे नमः ओम तुष्टे नमः कुलदेवताय नमः ब्राह्मणे नमः माहेश्वर्ये नमः गौमार्ये नमः वैष्णवे नमः पाराग्ये नमः ओम इंद्राय नमः दुर्गाय नमः गणाधिपाय नमः ओम क्षेत्रपालनितः दिवेदः सर्वपरिषदति दुर्गाणि विश्वानावे वसिन्धुं दुरितात्यग्निः सामग्निवर्णां तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणमहं प्रपद्ये सरसजये नमः अग्ने त्वं वारयानव्योऽस्मान् स्वस्तिभिरति दुर्गाणि विश्वाः ओष्ठवर्चे बहुलानपूर्वे भवादो गायतनयाय संयोः विश्वानि नो दुर्गः जातवेदः सिन्धुं ननावादुरितानि वर्षे अग्ने अत्रिवन्मनसा गृणानोः अस्माकं भोत्यपिता तनूनाम् वृतनाजकं सहमानवग्निं परमात्सदस्तारे मनः परिषदति दुर्गाणि विश्वाक्षामद्देवो विदुरितात्यग्निः प्रत्नोषिषमेढ्योद्भरेषु सदासहोदानं यच्छसत्सि स्वाञ्चाग्ने जनमं विप्रयस्यास्मभ्यन्यसौभगमायजस्व गोभिर्जिष्टमयुषोषिक्रन्दवेन्द्रविष्णोर्सञ्जरेम नागस्य कृष्णमुखिमुदानो वैष्णवे लोकैहार धीमहि तन्नो दुर्गे प्रचोदयात् हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनवगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानः अश्वपूर्वामृतमध्यामस्तिनारप्रबोधिनीं श्रियं देवी ममत्वये श्रीर्मा देवी क्षतराम् आंसोऽस्मितां हिरण्यप्राकारामार्द्रां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थिरां रत्नवर्णां तामिहोपत्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियल्लोके देवजुष्टामुदाराम् तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां तां वृणे आदित्यवर्णेन वसोऽधिजातो वनस्पतिस्तव वृक्षोऽथ बिल्वः सस्यफलानितर्वणादन्तमायान्तरायाश्च भाग्या लक्ष्मीः उभयदुवां देवशः कीर्तिश्च मणिना सह प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुतिपाशामलां ज्येष्ठावलक्ष्मीर्नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वाणि मे गृहात् दन्तद्वारां दुरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरीं सर्वभूतानां तामिहोपत्वये श्रियाम् मनसः वाचः सत्यमशीमहि पशूनां रूपमन्नस्य मयि श्रीश्रयदायशः कर्तमेन प्रजा भूता मयि सम्भवकर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपश्रियं स्निग्धाभिजिक्रीरवसमे गृहे विजयदेवी मातरं श्रियं वासय मे कुले आर्द्रां पुष्करिणीं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो महावः आर्द्रायकर्णीं यस्मिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो महावः तां महावः जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽश्वान् विन्देयं पुरुषाणां महादेव्यै च विद्महे विष्णुपत्नी च धीमहि तन्नो लक्ष्मी प्रचोदयात् याददाद्रभसमेणच्युतं दिवो दासम्मध्यस्वायादावशे याजस्वन्दमाजकादावसम्मणिं दाते दात्राणि विषा सारस्वती यक्षुष्मेभिर्भिषकायै वारुजत्सानो गिरीणां दाभिषेभिरोर्भिः पारावदग्निमवाजयनुरक्तिभिः सरस्वती देवनिरो निवर्हय प्रजां विश्वस्य विषायस्य वाहिनाः उदक्षितिभ्यो मणिरविन्दो विषमेभ्यो श्रवो वाजिनीवती प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यावतो यस्त्वा देवी सरस्वत्यमब्रूते घने हिते हिरण्यवृत्रदौर्ये त्वं देवी सरस्वत्यवावाजे वाजिनी
तदा पूषे वानस्तरेन् पुरस्यान सरस्वती घोरा हिरण्यवर्तनिः रुद्राग्नेवक्षिरत्वयन् यस्यानन्दो अग्रोदस्तेजश्चारिष्टुर्णवः अमश्चरादिरोरोपदे सानो विश्वादित्यस्तुरण्यादवारि अतन्द्रहे वसूर्याः उदरप्रिया प्रियासो रक्तस्वादासजुष्टा सरस्वती स्तोम्याः भूते आवपुरुषे पार्थिवान्युरजो अन्तरिक्षम् सरस्वती हृदस्पादो त्रिषधस्ता सप्तधा पञ्चजाता वर्धयन्ति वाजे वाजे हव्या भूते नयामाहिम्ना महिना जयगीते जुम्नेभिरण्यासामा तथा योगहरे विपणे कृतोपस्तुत्या चिकित्सा सरस्वती सरस्वत्यभिनोने निवस्यो मापस्परिः पयासामानाधागे युषस्वानः सख्यावेश्या जमातत्क्षेत्रान्यराराणि गन्वा देवी च विद्महे ब्रह्मपत्नी च धीमहि तन्नो वाणी प्रचोदयात् ॐ सं समिद्यो वसे बृहन्नग्ने विश्वान्यर्या इनस्पदे समिध्यसे सनावसोऽन्यभर सङ्गच्छद्भवसंवादद्धं सम्भोमनाः जानताम् देवाभागे यथा पूर्वे संजानाना उपासते समानमन्द्रस्वनीतिस्समानी समानं मनसः चित्तमेनाम् समानं मन्द्राभिमरेण वो हविषा जोमि समानीभागो निस्समाना हृदयानि वः समानमस्तु मनो यथा वस्सु सहासादि सपरिवार ब्रह्म सावित्रिभ्यां नमः। ओम यत्पुरुषं विराजत्तदिधाव्याकृतयन्ने मुखं विघ्नस्यो बाहोगा गुरुपादाक्षेदे दिव्यां गिरस्जातवेदशां चरिष्ठधोः ममद्रभीदशोदिषः ब्रह्म सावित्रिभ्यां नमः। धूपमाग्रापयामि उपानन्दविदमागमनीयं समर्पयामि। ब्राह्मणो अस्य मुखामाने बाहुराः निकृतः ओरोदरस्य गद्वैष्यः मध्यां ये जनचिवश्चित्रन्नतनं ज्योतिर्वैश्वानरं बृहते ब्रह्म सावित्रिभ्यां नमः। स्थापितदीपं दर्शयामि। धूपदीपानन्तरमिदमाचमनीयं समर्पयामि। भूर्भुवस्सुवः चंद्रमा मनासो जातश्चक्षो सूर्यो जायता मुखादिन्द्रश्चाग्निश्च प्राणात् वायुराजायता सावित्रिभ्यां नमः। चनकानि भक्ष्यप्रियेषां एतत्सर्वमृतं महानैवेद्यं निवेदयामि। अमृतापितामृति आचमनीयं समर्पयामि। भूर्भुवस्सुवः नारिकेलगण्डद्वयं कदलीफलानि षट्पञ्चफलानि बीजापूरफलानि नारिन्दफलं दाडिमीफलं च एतत्सर्वं ममकं महानैवेद्यं निवेदयामि। अमृतापितामृति आचमनीयं समर्पयामि। भूर्भुवस्सुवः आसेदन्तरिक्षं लोकाङ्गकल्पयन् निवेदयामि। समस्तोपचारान् समर्पयामि। சவர்த்தியா போடு, நிறைய போடு. போடு, அதே போடு, நல்லா ஒரு தோசை போடு. அதை போட்டு பழகுடா. श्री
समस्त अपराध क्षमापणार्थं कर्पूर नीराजनं संदर्शयामि आगमनीयं समर्पयामि दिव्यरक्षां धारयामि ओम हर ओम यो वां पुष्पं वेदा पुष्पवान् पुष्पवान् भवति चन्द्रभावां पुष्पं पुष्पवान् प्रजावान् पुष्पवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति अग्निर्वामायतनम् आयतनवान् भवति यो आयतनं वेद आयतनवान् भवति आपो वा अग्निरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति वायुर्वामायतनम् आयतनवान् भवति यो वायोरायतनं वेद आयतनवान् भवति आपो वै वायोरायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति असो वैरपन्नवामायतनम् आयतनवान् भवति यो श्रवद आयतनं वेद आयतनवान् भवति आपो वा श्रवद आयतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति चन्द्रमा वामायतनम् आयतनवान् भवति आयतनं वेद आयतनवान् भवति आपो वै चन्द्रमसायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति नक्षत्राणि वामायतनम् आयतनवान् भवति यो नक्षत्राणाम् आयतनं वेद आयतनवान् भवति आपो वै नक्षत्राणाम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति पर्जन्यो वामायतनम् आयतनवान् भवति यः पर्जन्यस्यायतनं वेद आयतनवान् भवति आपो वै पर्जन्यस्यायतनम् आयतनवान् भवति एवं वेद यो वामायतनं वेद आयतनवान् भवति संवत्सरो वामायतनम् आयतनवान् भवति यः संवत्सरस्यायतनं वेद आयतनवान् भवति आपो वै संवत्सरस्यायतनम् आयतनवान् भवति एवं वेद यो सुनामं प्रतिष्ठितां वेद प्रत्येव तिष्ठति राजाधिराजाय प्रसख्यसायिने नमो वयं वै श्रवणाय कुर्महे कामान् कामकामाय मह्यम् कामेश्वरो वै श्रवणो दधातु वेदाय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरति भूतेषु गुहायां विश्वमूर्तिषु तय्यज्ञस्त्वं षट्कारस्त्वम् इन्द्रस्त्वं चतुर्भुजस्त्वं विष्णुस्त्वं ब्रह्मत्वं प्रजापतिः ज्योतिरसोऽमृतं ब्रह्मगोर्भवस्सु वरो कर्मणान प्रजयाधनेन त्यागेनैके अमृतत्वमानुषो परेण नागम्निहितं गुहायां विभ्राजते तद्विलयो विशन्ति वेदान्तविज्ञानसंस्थितार्थाः सन्न्यासयोगादिलयशुद्धत्वाः ते ब्रह्मलोके दुर्बलान्तकाले परामलात् परिमुच्यन्ति सर्वे चक्रं विभावं परमेष्टबोधं यत्पुण्डरीकं रमणजाग्यस्तां तथा विचक्रं गगनं विलोकस्तस्मिन् तस्तुपाश्रव्यम् यो वेदादोस्वर प्रोक्तो वेदान्ते च प्रतिष्ठितः तस्य प्रकृतेरस्य परस्य महेश्वरः श्रीवारब्रह्मसावित्र्याः नमः మీ చేతిలో ఉండే పుష్పాలని బాగా ప్రార్థన చేసుకొని ఈ ప్లేట్లో వేయండి. వేదం వచ్చేసి ఇప్పుడు అవతారాలు జరుగుతాయి. అప్పుడు మీ యొక్క కోరికలతో పాటు అక్కడ స్వామివారికి అమ్మవారికి ఇవి చేరుతాయి.
ఇదే జ్ఞానినామపి చేతాంసి దేవి భగవతే మీరు ప్రార్థన చేసుకొని ఈ పుష్పాలు దీంట్లో వేస్తూ ఉండండి. అక్కడ చెప్పిస్తూ ఉంటారు. ఇది వచ్చేసి అమ్మవారికి మన యొక్క కోరికలన్నీ తీరాలా అని చెప్పననేసి ప్రార్థన చేసుకునే శ్లోకము. కాబట్టి నిదానంగా అందరూ చెప్పేసి ఆయన చెప్పింది విని అదే విధంగానే మళ్ళీ పలకండి. శ్లోకం దాని ఓం జ్ఞానినామపి చేతాంసి భగవతే సా బలాదాకృష్య మోహాయ మహామాయా ప్రయచ్చతి దుర్గే స్మృతా హరసి భీతిమశేషజంతో స్వస్థై స్మృతాం అతిమతీవ శుభాన్ దదాసి దారిద్ర్య దుఃఖ భయహారిణికాత్వదన్యా సర్వోపకారకరణాయ సదాద్రిచిత్తా సర్వమంగళమాంగళ్యే సర్వార్థసాధకే శరణ్యే త్ర్యంబకే గౌరీ నారాయణ నమోస్తుతే శరణాగత దీత్రార్థ పరిత్రాణపరాయణే సర్వస్యార్తి హరే దేవి నారాయణి నమోస్తుతే సర్వస్వరూపే సర్వేషే సర్వశక్తి సమన్వితే భయేభ్యస్త్రాహినో దేవి దేవి నమోస్తుతే దుర్గే దేవి నమోస్తుతే భోగానుశేషాణే అపహంసి తుష్టా దుష్టాతు కామానే సకలానభీష్టానే భావాశ్రితామానే విపన్ననానా వామాశ్రితాఖ్యా యతాం ప్రయాంతి సర్వబాధా ప్రశమనం త్రైలోక్యస్యాఖిలేశ్వరీ ఏవమేవ త్వయా కార్యం అస్మద్వైరివినాశనం నమో దేవ్యై మహాదేవ్యై శివాయై సతతం నమః నమః ప్రకృత్యై భద్రాయై నియతాం ప్రణతాస్మతా నమస్కారం చేసుకోండి. అలాగే కింద కూర్చోండి. పార్వతీపతగే హర హర మహాదేవ దేవదేవోత్తమాయ దేవదా శారదమ భౌమాయ అఖిలాండ కోటి బ్రహ్మాండ నాయకాయ జయా విజయీ భవ సపరివార బ్రహ్మ సావిత్రి ప్రీత్యర్థే మంత్రలక్షణ ప్రిగే ఋగ్వేదమాశ్రావయ అగ్నిమేళే పురోహితం యజ్ఞస్య దేవ మృత్యుజో హోతారం రత్నధాతవం ఓం అహమేవైవాహమహమేవ స్వయమేవాహమహమేవ స్వయమేవైవ స్వయమిదమిదం స్వయమేవైవ స్వయమిదం
स्वयमिदं स्वयं स्वयमिदं वदामि वदामीदं स्वयं स्वयमिदं वदामि इदं वदामि वदामीदमिदं वदामि जुष्टं जुष्टं वदामीदमिदं वदामि जुष्टं वदामि जुष्टं जुष्टं वदामि वदामि जुष्टं देवेभिर्देवेभिर्जुष्टं वदामि वदामि जुष्टं देवेभिः जुष्टं देवेभिर्देवेभिर्जुष्टं जुष्टं देवेभिरुतोत देवेभिर्जुष्टं जुष्टं देवेभिरुत देवेभिरुतोत देवेभिर्मानोषेभिर्देवेभिर्देवेभिर्मानोषेभिः उतमानोषेभिर्मानोषेभिरुतोतमानोषेभिः मानोषेभिरितिमानोषेभिः यं कामये कामये यं कामये तं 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 कामये यं कामये तं तं कामये तं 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 कामये कामये तं तामुग्रमुग्रं तं तं कामये कामये तं तामुग्रं तामुग्रमुग्रं तं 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 तामुग्रं गृह्णामि गृह्णामि उग्रं तं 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 तामुग्रं गृह्णामि तं तमिदितं तं उग्रं गृह्णामि गृह्णामि उग्रमुग्रं गृह्णामि तं तं गृह्णामि उग्रमुग्रं गृह्णामि गृह्णामि तं तं गृह्णामि गृह्णामि तं ब्रह्माणं ब्रह्माणं तं गृह्णामि गृह्णामि तं ब्रह्माणं तं ब्रह्माणं ब्रह्माणं तं तं ब्रह्माणं तं तं ब्रह्माणं तं तं ब्रह्माणं ब्रह्माणं तं तं ब्रह्माणं ब्रह्माणं तं तं ब्रह्माणं ब्रह्माणं तं तमृषेमृषेन्तं तमृषेन्तं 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 ऋषेन्तं तमृषेमृषेन्तं सोमेधां सोमेधां तमृषेमृषेन्तं सोमेधां तं सोमेधां सोमेधां तं तं सोमेधां सुमेधामिति सोमेधाम् अहमेव स्वयमिदं वदामि जुष्टं देवेभिरुतमानोषेभिः यं कामयेतं तामुग्रं गृह्णामि तं ब्रह्माणं तमृषेन्तं सोमेधाम् ब्रह्मणामित्रेभ्यः नमः ऋग्वेदं समर्पयामि देवदेवोत्तमाय देवदाः सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्डनायकाय विजयी भव यज्ञलक्षण प्रिये यज्ञलक्षणं यजुर्वेदमाश्रावय ॐ इषेत्तोर्जेत्तायवस्तो वायवस्तो देवो वस्विता प्रार्पयनुश्रेष्ठतमाय वामने ॐ भागं देवेभ्यो देवेभ्यो भागं भागं देवेभ्यो देवेभ्यो भागं भागं देवेभ्यो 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 विदधाति दधाति देवेभ्यो देवेभ्यो विदधाति विदधाति दधाति विदधात्यायं न्यायं दधाति विदधात्यायं दधात्यायं न्यायं दधाति दधात्यायं प्रप्रायं दधाति दधात्यायं आयं प्रप्रायं न्यायं प्रचन्द्रमा चन्द्रमा प्रायं न्यायं प्रचन्द्रमा आयं नित्यायं प्रचन्द्रमा चन्द्रमा प्रचन्द्रमा श्रति चन्द्रमा प्रचन्द्रमा श्रति चन्द्रमा श्रति चन्द्रमा चन्द्रमा श्रति दीर्घं दीर्घं गिरति चन्द्रमा चन्द्रमा श्रति दीर्घं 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 गिरति दीर्घमायुरायुर्दीर्घं गिरति दीर्घमायुः दीर्घमायुरायुर्दीर्घं दीर्घमायुः आयुरित्यायुः गर्भाश्च मे वत्साश्च मे त्रिविश्च मे त्रिवीच मे नित्यवाश्च मे नित्यो हि च मे पञ्चाविश्च मे पञ्चावी च मे निर्भर्तश्च मे त्रिवत्सा च मे दुर्यवाश्च मे दुर्यो हि च मे वष्टवाश्च मे वष्टो हि च मे उक्षा च मे वशा च मर्गभश्च मे देहश्च मे रुद्राश्च मे धेनुश्च महायुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतां पानो यज्ञेन कल्पतां ज्ञानो यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतां श्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाक् यज्ञेन कल्पतां आत्मा यज्ञेन कल्पतां यज्ञो यज्ञेन कल्पतां ब्रह्मणामित्रेभ्यः नमः यजुर्वेदं समर्पयामि देवदेवोत्तमा देवदाः सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्डनायकाय विजयी भव
गानलक्षणप्रिये सामगानमाश्रावय ॐ देवदेवोत्तमाय देवता सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्डनायकाजिगा विजयी भव तंत्रलक्षणप्रिये अथर्वण वेरमाश्रावय ॐ शन्नो देवीर्भटाय आवो भवन्तु वीरये श्रेयोरभिश्रावन्तु नः भद्रं कर्णेभिः शृणुयामदेवा भद्रं पश्येमाक्षभिर्यजत्राः श्रीरङ्गैः स्तुष्टवान् सहस्रभिर्व्यासेम देवहितं यदायुः शन्नो मित्रशम्भरो न शन्नो भवद्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णोरुक्रमः ब्रह्मणा पितृभ्यां नमः अथर्वणवेदं समर्पयामि देवदेवोत्तमाय देवता सार्वभौमाखिलाण्डकोटि ब्रह्माण्डनाय जगविजयी भव स्तोत्रप्रिये नारायण सूक्तप्रिये नारायण सूक्तमाश्रावय सहस्रशीर्षं देवं विश्वाक्षं विश्वशम्भुवं विश्वं नारायणं देवमक्षरं परमं पदम् विश्वतः परमां नित्यं विश्वं नारायणगुं हरिं विश्वमेवेदं पुरुषस्तद्विश्वमुपजीवति पतिं विश्वस्यात्मेश्वरगुं शाश्वतगुं शिवमच्युतं नारायणं महाज्ञेयं विश्वात्मानं परायणं नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरं ब्रह्मतत्त्वं नारायणः परः नारायणपरो ध्यानं नारायणः परः यच्च जगत् सर्वं दृश्यते श्रूयते वा अन्तर्बहिश्चगत् सर्वं व्याप्य नारायणः स्थितः अनन्तमव्ययं कविगुं समुद्रेऽङ्गं विश्वशम्भुवं पद्मकोशप्रतीकाचकं हृदयं चाप्यथोमुखा अथो निश्चाविदस्यान्ते नाभ्यामुपरि तिष्ठति ज्वालमालाकुलं भाति विश्वस्यायतनं महत् सन्दनगुं शिलाभिस्तुलम्भत्यागोषसन्निभा तस्यान्ते सुचिरगुं सूक्ष्मं तस्मिन् सर्वं प्रतिष्ठिता तस्य मध्ये महानग्निर्विश्वाब्धिर्विश्वतो मुखः शोक्रभग्वदनं तिष्ठन्नाहारवदनः कविः निर्यगोर्ध्वमदशायीरश्वयस्तस्य सन्तता सन्दापयति सन्देहमापादतमस्तकः तस्य मध्ये वह्निशिखामीयोऽध्वा व्यवस्थितः नीलतोरिलमध्यस्था विद्युल्लेखे भास्वरा नीवारशोकवत्तन्वे पीताभासस्य नोपमा तस्याः शिखाया मध्ये परमात्मा व्यवस्थितः स ब्रह्म सदिवः सहरिश्चेन्द्रसोऽक्षरः परमस्वराट् पृथगं सत्यं परं ब्रह्म पुरुषं कृष्णपिङ्गलम् ऊर्ध्वरेणं विरूपाक्षं विश्वरूपाय वै नमो नमः नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् ब्रह्मणा पितृभ्यो नमः विष्णुसूक्तं समर्पयामि देवदेवोत्तमाय देवता सार्वभौमाय अखिलाण्डकोटि ब्रह्माण्डनायकाय जगविजयी भव संगीतप्रिये संगीतगानमाश्रावय शूलपाणिनन्दनं वज्रपाणिनन्दनं शूलपाणिनन्दनं दण्डपाणिपूर्वजं दण्डपाणिमाश्रये दण्डपाणिपूर्वजं दण्डपाणिमाश्रये अपादरागमोदकं सदा विमुक्तिसाधकं सदं विलासिलोदरक्षकम् अनायकैकनायकं विलासिदेवदैत्यकं प्रदाशुभाशुनाशकं नमामि तं विनायकम् भीकरं नभोगिताकभास्वरं नमः सुरारिनिर्जरं नदाधिकावलङ्घनं
सुरेश्वरं निधीश्वरं गणेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरं समस्तलोकशङ्करं निरस्तदैत्यपुञ्जरं तदेतरोदरं परं वरे भवक्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्करम् अकिञ्चनाद्रिमार्जनं चिरन्तनोक्तिभाजनं पुरारिपूर्वनन्दनं सुरारिधर्मशर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणं नितान्तकान्तदन्तकान्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनं तरे निरन्तरं वसन्तमेरयोगिनां तमेकदन्तमेव तं विचिन्तयामि सन्ततम् महागणेश पञ्चरत्नमादरेण सोऽहं प्रकल्पते प्रभातके हृदि स्मरं गणेश्वरम् अरोगतामदोषतां सुसाहितीं सुपुत्रतां समायुधाग्यरष्टभूतिमभ्युपैति सोऽधिनादे मूषिकवाहनमोदकहस्ता चामरकर्णविलम्बितसूत्रा वामनरूपमहेश्वरपुत्रा विघ्नविनायकपाद नमस्ते अपराध క్షమాపణ స్తోత్రంగా చెప్పండి. நீங்க ஆரம்பிங்க. ఇది ఏమి అపరాధస్తం నమంత్రం నోయంత్రం అదేనా చెప్తారా? என்ன சொல்ற? நீங்க சொல்லி வச்சேன்னா அவன் சொல்லுவான். அப்படியா? நமந்திரம் நோயந்திரம் நவந்திரம் நோயந்திரம் ததபி ஜானே ஜானே ஸ்துதிமஹோ அஜாஸ்வானம் தியானம் ததபி ஜன ஜானே ஸ்துதிகதாः न जाने मुद्रास्ते तदपि जन जाने विलपनं परं जाने मातस्तदनुसरणं क्लेशहरणं विधेरज्ञानेन द्रविणविरहेण रसतया विधेया शक्त्या तव चरणयोः अच्युतरभूत तदेतक्षन्तव्यं जननि